श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 47వ దశకము ఉలూఖల బంధనము. ఏకదా దధివిమాథకారిణీం మాతరం సముపసేదివాన్ భవాన్ స్తన్యలోలుపతయా నివారయన్ అంకమేత్యపపివాన్ పయోధరౌ. अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीश दहने परिसृतं धर्तुमाशु जननी जगामते. सामिपीतरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितम् हन्तदेवदधिभाजनं त्वया उच्चलध्वनितमुच्चकैस्तदा संनिशम्य जननी समादृता त्वद्यशो विसरवद्ददर्शसा सद्य एव दधिविस्तृतं क्षितौ वेदमार्गपरिमार्गितं मृषा त्वामवीक्ष्य परिमार्गयन्त्यसौ संददर्श सुकृतिन्युलूखले दीयमाननवनीतमोतवे. त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशु सा रोषरूषितमुखी सखी पुरो बन्धनाय रशनामुपाददे. बन्धुमिच्छति यमेव सज्जनः तं भवन्तमयि बन्धुमिच्छति. सा नियुज्य रशना गुणान् बहून् द्व्यङ्गुलोऽनमखिलं किलैक्षत. विस्मितोत्स्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यताम् नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः. स्थीयतां चिरमुलूखले खले त्यागता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः. यद्यपाशसुगमो विभो भवान् संयतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात्.